त्यखिलशक्तिधरस्वधाम्ना अन्यांश्चहस्तकरणश्रवणपदादीन् प्राणान्नहो भगवते पुरुषादिभ्यम् उपास्महे नृसिंहाख्यं ब्रह्मवेदान्तगोचरम् न्दन तापत्रयविनाशार्थं बालार्कवर्णाभशरीराजदक्षतायां वात्सल्यभावे जननीस्वरूपम् गङ्गाधरेन्द्रं निे हि संसामुक्तिमार्गं समाधिमार्गे विनिबद्धनिष्ठं सिद्धिश्च सर्वापि समाश्रिता गङ्गाधरेन्द्रः त्यादिधर्मैरतिशुभिदन्तं बहुशोभिमानं भाग्योदयार्कं प्रजिहासकानां गङ्गाधरीन्द्रं विज्ञानपूर्णोक्तिसुबोधकं सद्ग्रन्थराशि रचितार तस्य बुद्धौ सुविराजमानम् ओ गङ्गाध ुतनादमेष्य तत्रापि समाध्यवस्था मनोन्मनीं प्राप्य चतुष्टिमन्तम्

मात् पितर्तुं भवकर्णधारम् गङ्गाधरे प्रदत्तदीक्षं गुरुराजमूर्तिं गङ्गाधरीन्द्रं मुनिमाष्टदेहं स्वानन्दपानं गुरुपादभक्त्या कृत्वा कृतार्थो भवितुं प्रदत्तः मोक्षप्रदन्तं नरसिंहरूपम् गङ्गाधरीन्द्रं निमाश्रयेऽहम् आनन्दबोधेन्द्रसरस्वतीति गङ्गाधरीन्द्राख्यसुभिक्षुशिष्यः गुरुबङ्घ्रिभक्त्येव कृतस्तपुजं स्वानन्दमाप् पुरुषं पुराणं पश्यन्ति देवं रज सन्ति